येनाक्षर साम्राज्यमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौतागिरः पुंसां विमलैः शब्दवारिभिः समश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मनुत्रयं। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य वैदिकेन योपाकरोत्तं प्रपरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसंग्रहः। इष्टुपसंख्यानवति शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। गतकक्षायाम् अस्माभिः प्रगृह्यसंज्ञाप्रकरणं प्रारब्धमासीत्। ईदूतेत् द्विवचनं प्रगृह्यम् इति सूत्रं प्रारब्धं। तत्र ईदाद्यन्तं यत् द्विवचनं तस्य प्रगृह्यसंज्ञां शास्ति ईदूतेत् द्विवचनम् इति सूत्रं। तस्य सूत्रस्य अनन्तरम् इदं सूत्रं वर्तते अदसोमात् इति। इदं सूत्रम् अपि ईकारस्य एकारस्य अथवा ऊकारस्य च प्रगृह्यसंज्ञां शास्ति। तर्हि किमर्थमिदं सूत्रम् अपेक्षितम्? पूर्वस्मात् सूत्रात् किम् अत्र प्रगृह्यसंज्ञा न प्रवर्तेत इति शङ्का मनसि भवति। तर्हि इदं सूत्रं किमर्थम् आरब्धम् इति पूर्वं तावत् आलोचनीयं। तस्य कारणं किं पश्यामः। अदसोमात् इदं सूत्रं द्विपदात्मकं सूत्रम्। अदसः इति एकं पदं, मात् इति द्वितीयं पदम्। अदसः इति षष्ठी विभक्तिः, मात् इति पञ्चमी विभक्तिः। अधस्सम्बन्धी यो मकारः तस्मात् परः प्रगृह्यं। कस्य प्रगृह्यसंज्ञा? तर्हि ईदूदेदिति अनुवर्तते। पूर्वस्मात् सूत्रात् ईदूदेत् इति प्रगृह्यम् इति च अनुवर्तते। अधसः अधस्सम्बन्धी यो मकारः तस्मात् परः ईत् ऊत् एत् इति एते वर्णाः तेषां प्रगृह्यसंज्ञा भवति इति अक्षरादेव पदादेव अर्थः ज्ञायते। एवं वा? इदं सूत्रं किमर्थम् आरब्धम् इति चेत् अद्विवचनार्थोऽयम् आरम्भः। अस्य सूत्रस्य आवश्यकता किमर्थम्? यदि इदमपि सूत्रम् ईकारान्तस्य ऊकारान्तस्य एकारान्तस्य च प्रगृह्यसंज्ञां शास्ति, तर्हि तत् पूर्वस्मादेव सूत्रात् लभ्यते खलु। किमर्थमिदं सूत्रम् आरब्धं सूत्रकारेण इति चेत्, इदं सूत्रम् आरब्धम् अद्विवचनार्थम्। पूर्वतनं सूत्रं यदस्ति तत्सूत्रं द्विवचनविषयकं वर्तते। ईदाद्यन्तं यत् द्विवचनं तत्र प्रगृह्यसंज्ञा भवति। अत्र तावत् ईदाद्यन्तं भवतु, यदि स ईदाद्यन्तं यत् मात्परः स्यात्, अधस्सम्बन्धी च स्यात्, तर्हि अद्विवचने अपि प्रगृह्यसंज्ञा भवेत् इत्येवमर्थम् इदं सूत्रम् आरब्धं भवति। अवगतं वा? इदं सूत्रम् अद्विवचनार्थम् आरब्धं। बहुवचने एकवचने च भवति। यदि एकवचने अधशब्दस्य मकारात् परः यदि ईकारः विद्यते चेत्, ईकारो विद्यते चेत्, तर्हि तत्रापि ऊकारः ईकारः एकारश्च विद्यते चेत् तर्हि तत्र प्रगृह्यसंज्ञा भवति। बहुवचनेपि भवति, द्विवचनेपि भवति। एवं क्रमः। अद्विवचनार्थोऽयम् आरम्भः। वृत्तिं पश्यामः। अदसः सम्बन्धीयो मकारः तस्मात् परे ईदूदेतः प्रगृह्यसंज्ञा भवन्ति। अवगतं वा? अदसः इति षष्ठीविभक्तिः। अत्र षष्ठीविभक्तेः स्थानम् इत्यर्थः नास्ति। अत्र षष्ठीविभक्तिः अत्र अनिर्धारितसम्बन्धविशेषा षष्ठी नास्ति। अनिर्धारितसम्बन्धविशेषा नास्ति अत्र, निर्धारितसम्बन्ध अत्र अवयव अवयवभावसम्बन्धः। अधस्सम्बन्धी योऽयं मकारः अवयवभूतः तस्मात् परः यः ईकारः ऊकारः एकारश्च तस्य प्रगृह्यसंज्ञा भवति इति सूत्रार्थः। अवगतं वा? तस्य उदाहरणानि पश्यामः। अमी अत्र, अमी इति कस्य रूपमिदम्?
असौ अमु अमी इति बहुवचनमेव साक्षात् बहुवचन रूपं साक्षात् दीयते किमर्थम् इति चेत् द्विवचनं यदि प्रदर्श्यते चेत् तर्हि शंका जायेत अरे एतत्तु पूर्वस्मादपि सूत्रात् सिद्ध्यति खलु इति अतः अस्य सूत्रस्य आदिमम् उदाहरणं बहुवचन रूपं प्रदर्श्यते अमी अत्र अमी आसते एवं ऊकारः ऊकारस्य रूपं अमू अत्र अमू आसाते अत्र द्विवचनम् अवगतं वा सौ अमू अमी इति भवति रूपम् अमू इति द्विवचनम् अमू अत्र एवं अमू आसाते आस्ते आसाते आसते द्विवचनं बहुवचनं च दीयते एकारस्य नास्ति उदाहरणम् इति उच्यते अधःसम्बन्धीयोऽयं मकारः तस्मात् परः एकारः इति कुत्रापि नास्ति मकारादनन्तरः अधःसम्बन्धी मकारात् अनन्तरः एकारः न विद्यते कुत्रापि अतः तस्य उदाहरणं न सम्भवति अतः एकारस्य उदाहरणं नास्ति अवगतं वा अवगतम् अस्तु अस्य एकैकम् उदाहरणं पश्यामः अमी अत्र अत्र किं किं भवति अधस्थिति पदम् अधस्थिति प्रातिपदिकं तस्य तस्मात् परः जस् इति प्रत्ययः औ जस् बहुवचनं प्रथमाविभक्तौ बहुवचनं तस्य जसः किं भवति शी इति आदेशः भवति जसश्री इति को अर्थः तस्य जसश्री इत्यस्य स्मर्यते वा जस् प्रत्ययस्य स्थाने शी आदेशः शी इति आदेशः भवति कदा भवति सर्वदा भवति वा अष्टाध्यायी वर्तते वा नपुंसकलिङ्गे एव वा नपुंसकलिङ्गे इति वा किमन्ये सर्वनाम सर्वनाम स्थाने आमामाम् सर्वनाम्नः सर्वनाम्नस्मै नसिंह्योः स्मात्स्मिनौ तत्र पश्यन्तु अष्टाध्यायी विद्यते चेत् पश्यन्तु सप्तमाध्यायस्य प्रथमे पादे आदौ एव वर्तते 7-1 अलब्धं वा सर्वनाम्नस्मै इति सूत्रमेकं वर्तते तस्मात् परः सर्वनाम्नस्मै ङसिंयो स्मात्स्मिनौ पूर्वादिभ्यो नवभ्यो वा जसः सर्वनाम्नः इति अनुवर्तते सर्वनाम्नः उत्तरस्य किं भवति जसः शी इति आदेशो भवति तेन किं भवति अधस् इति सर्वनामपदं सर्वनामसंज्ञकं पदं तस्मात् परः अङ्गं तस्मात् परस्य जसः शी इति आदेशो भवति तदनन्तरं किं भवति त्यदादीनामः इति सूत्रं त्यदादीनामङ्गानां विभक्तौ परतः अ इति आदेशो भवति अकारादेशो भवति अन्त्यस्य स्थाने सकारस्य स्थाने अकारः अद अ त्यदादीनामः इति अकारः जसः शी इति आदेशः तदनन्तरं किं भवति अद इति अकारस्य सकारस्य स्थाने विद्यमानस्य अकारस्य च अतोगुणे इति पररूपं भवति एकादेशः पररूपं तदनन्तरं शी इति एकारः वर्तते अद इति अकारस्य शी इति ईकारस्य च परस्परं किं भवति आद्गुणः इति गुण एकादेशो भवति अदे इति भवति रूपम् अदे इति जाते किं भवति एत ईद् बहुवचने इति सूत्रं वर्तते अष्टाध्यायी मध्ये अष्टमाध्याये तृतीये पादे वर्तते इदं सूत्रम् अदसोसेर्दादुदोमः एत ईद् बहुवचने इति सूत्रम् 8-3 मध्ये अष्टमाध्यायस्य तृतीये पादे वर्तते प्रायेण द्वितीये पादे महोदय द्वितीये वा ओ क्षम्यता क्षम्यता एकशीतितमं सूत्रं सत्यम्
लब्धं वा अदसोसेर दादु दोमः इति वर्तते तस्मादनन्तरम् एत ईद् बहुवचने इति सूत्रम् अदसः असेः इत्युक्ते असकारान्तस्य अदसः यदा सकारान्तं न भवति तस्य अदसः अदसः असेः दात् उ दकाराद् उत्तरस्य उकारादेशो भवति दस्य मकारादेशो भवति दादु दो मह दात् उ दह मह दकाराद् उत्तरस्य विद्यमानस्य वर्णस्य स्थाने उ इति आदेशो भवति दकारस्य च स्थाने मकारादेशो भवति तस्य अनन्तरं सूत्रम् एत ईद् बहुवचने तत्सर्वम् अनुवर्तते अत्र अदस् सम्बन्धी यो दकारः कीदृशः अदस् अदस् स्यात् तत्र अयमदस् शब्दः असकारान्तस्यात् असकारान्तस्य अदसः किं भवति दकारस्य स्थाने मकारादेशः एकारस्य बहुवचने विद्यमानस्य एकारस्य किं भवति ईकारादेशः एत ईद् बहुवचने अवगतं वा तेन अत्र मकारः दकारस्य स्थाने एकारस्य स्थाने ईकारः अमी इति रूपम् अवगतं वा एवं च अमी इति रूपं जातम् अमी इति रूपम् इदानीम् अदशब्दसम्बन्धीयोऽयं मकारः तस्मात् परः ईकारः विद्यते अत्र विद्यते वा परमिदं द्विवचनान्तं नास्ति ईदाद्यन्तं यद्विवचनं तत्प्रगृह्यसंज्ञकं भवति इति सूत्रात् पूर्वस्मात् सूत्रात् अत्र प्रगृह्यसंज्ञा न प्राप्नोति स्म तत्प्रापणार्थं तां संज्ञाम् अत्र सम्पादनार्थम् अत्र किं भवति इदं सूत्रं प्रविष्टं भवति उपयुक्तं भवति अमि अस् अदसोमात् इति अदशब्दसम्बन्धीयो मकारः तस्मात् परः ईकारः द्विवचनौ वा सोरि द्विवचनं वा अद्विवचनं वा अत्र किं भवति प्रगृह्यसंज्ञा भवति तेन अमी इति शब्दादनन्तरम् अत्र इति अकारे परे प्रगृह्यसंज्ञा अस्ति इति कारणेन प्लुतप्रगृह्या च नित्यम् इति प्रगृह्यभावो भवति प्रकृतिभावो भवति प्रकृतिभावात् अत्र सन्धिकार्यं न भवति अमी अत्र अथवा एवम् अमी आसते अवगतं वा आम् एवमेव अमू अत्र अमू आसाते अमू किं भवति अत्र कथं कथम् अमू इति भवति अदस् तदनन्तरं सु औ द्विवचनम् औकारे परे यदादीनामः इति अकारादेशः सकारस्य स्थाने अकारादेशः दकार दकारोत्तर अकारस्य सकारस्य स्थाने विद्यमानस्य अकारस्य च पररूपम् एकादेशः अतो गुणे तदनन्तरम् अद इति अकारस्य औ इति विभक्ति औकारस्य च परस्परं वृद्धिरेचि किं भवति अदौ इति रूपं भवति अस्ति वा एवम् इदानीम् अदसोसेर्दादु दोमः इति सूत्रात् किं भवति अदशब्दसम्बन्धीयोऽयं दकारः तस्मात् परः किं भवति उवर्णादेशो भवति दकारस्य च स्थाने मकारादेशो भवति इति असकारान्तस्य अदसः उत्तरस्य अदसः दकारस्य मकारः दात्परस्य उवर्णादेशः अयम् औकारः दीर्घः अस्ति तत्स्थाने यो विधीयते आदेशः सोऽपि दीर्घ एव भवति इति कृत्वा स्थानेन्तरतमः इति न्यायेन किं भवति ऊकारादेशः भवति यद्यपि तत्र सूत्रे दात् उ इति ह्रस्वः उकारः निर्दिष्टः तथा अपि अत्र विधीयमानः ऊकारः दीर्घस्य स्थाने अस्ति इति कारणेन सोऽपि दीर्घ एव दीर्घरूप एव आदिष्टो भवति
इति अमु इति रूपं भवति अवगतं वा अमु इति रूपं इदानीं जातं अत्रापि पुनः पश्यन्तु पूर्वस्मादपि सूत्रात् संपद्यते परन्तु विशेषविहितत्वात् अस्मादेव सूत्रात् प्रगृहसंज्ञा इति वक्तव्यम् ईदाद्यन्तं यद्विवचनं तस्य प्रगृहसंज्ञा भवति इति पूर्वस्मात् सूत्रादपि अत्र प्रगृहसंज्ञा सिध्यति तथा अपि अधशब्दसम्बन्धीयो मकारः तस्मात् परः यो ईकारः योऽयम् ऊकारः अथवा एकारश्च तस्य प्रगृहसंज्ञा भवति इति विशेषविहितत्वात् अस्मादेव सूत्रात् प्रगृहसंज्ञा कल्पनीया भवति तेन अमू अत्र अमू आसाते अत्र अनेन सूत्रेण प्रगृहसंज्ञा प्रगृहसंज्ञा अस्ति इति कारणेन प्रकृतिभावः प्लुतप्रगृह्य अचिनित्यम् इति तेन सन्धिकार्यं न भवति अमू अत्र अमू आसाते इति अवगतं वा इदानीं प्रत्युदाहरणानि पश्यामः यदि अत्र अस्मिन् सूत्रे अदसः इति सूत्रं अदसः इति पदं नास्ति केवलं मात् इति अस्ति मात् इति पदं वर्तते इदं सूत्रं केवलं मात् इति तदा को अर्थः भवति तस्य मकारादुत्तरस्य ईकारस्य ऊकारस्य एकारस्य च प्रगृहसंज्ञा भवति इति एवं वा अधशब्दसम्बन्धी इति नास्ति केवलं मकारात् परस्य ईदूदेतः प्रगृह्यसंज्ञा भवति इति सूत्रार्थः भवति तदा किं भवति शमी इति पदं शमी इति पदं शमी इत्यत्रापि मकारात् परस्य विद्यमानस्य ईकारस्य किं भवति प्रगृह्यसंज्ञा भवति तदा शमी अत्र इत्यत्र यणादेशः नैव सिध्यति एवमेव दाडिमी इत्यत्र दाडिमी इति पदं तत्र मकारादुत्तरस्य ईकारस्य प्रगृहसंज्ञा भवति तेन सन्धिकार्यं न स्यात् तद्वारणार्थम् अदसः इति उक्तम् अदशब्दसम्बन्धी यो मकारः तस्मात् परः एव ईकार ऊकार एकाराणां तस्मात् परे विद्यमानानाम् ईकार ऊकार एकाराणां प्रगृहसंज्ञा भवति इति सूत्रे सूत्रार्थे सति शमी अत्र दाडिमी अत्र इत्यत्र अतिप्रसङ्गः नैव भवति एवमेव यदि अस्मिन् सूत्रे क्षम्यतां दाडिमी इत्यत्र नीत्वा दाडिमी इति स्त्रीवाचकवृक्षं वा कथं दाडिमी इति दाडिमी इति वा दाडिमी स्त्रीवाचकमेव किमपि स्यात् दाडिमी इति फलविशेषः खलु दाडिमफलम् इति कथयामः दाडिमफलम् इति दाडिमी इति तस्य वृक्षस्य नाम वा स्यात् एवं शमी इत्यपि वृक्षस्य नाम एव शमी शमीवृक्षः इति एवमेव दाडिमी वृक्षः इति वा अथवा दाडिमी दाडिमफलं दाडिमी इति वृक्षस्य नाम अतः दाडिमफलम् इति उच्यते एवम् एवं च मात् इति पदं यदि अत्र सूत्रे न स्यात् अधसः इति एतदेव अस्ति अधशब्दसम्बन्धी योऽयम् ईकारः ऊकारः मकारः ईकारः ऊकारः एकारः तेषां किं भवति प्रगृहसंज्ञा भवति इति सूत्रार्थः चेत् तत्र किं भवति अमुके अत्र अमुकेऽत्र इत्यत्रापि प्रगृहसंज्ञा प्राप्नोति अधशब्दसम्बन्धी एकारः इति वचनेन अत्र अमुके इति एकं पदम् अमुके इति पदं कथं भवति पश्यामः अधस्थिति पदम् अव्ययसर्वनाम्नाम् अकच् प्राक्तेः इति अकच् प्रत्ययः भवति स च टिभागात् पूर्वं भवति प्रत्ययः परश्च इति इत्यस्य अपवादः प्राक्तेः अव्ययसर्वनाम्नाम् अकच् प्राक्तेः इति सूत्रम् अव्ययस्य
सर्वनाम्नां च किं भवति अकच्चिति प्रत्ययः भवति स्वार्थे भवति तस्य कोऽपि अर्थविशेषः नास्ति अकच् प्रत्ययः भवति तच टिभागस्य पूर्वं भवति अत्र टिभागः कः अदस्ति इत्यत्र अस्ति अस्ति इति भागः तस्मात् पूर्वं अकच् प्रत्ययः भवति अस्भागात् पूर्वम् अकच् प्रत्ययः भवति अद् अकच् अस्ति अस्ति तस्य विभक्तौ परतः त्यदादीनामः इति अकारादेशो भवति सकारस्य स्थाने अदकच् अस् इति अस्ति तस्मात् परः जस् प्रत्ययः जस् प्रत्ययस्य स्थाने शी इति आदेशः तस्मिन् शी प्रत्यये परे शी शी शब्दे परे किं भवति तदादीनामः इति सकारस्य अकारादेशो भवति सकारस्य अकारादेशे सति अकार टिभागः अस् भागः आसीत् पूर्वे पूर्वमत्र अकारः तस्मात् अकारात् परः अपि सकारस्य स्थाने पुनः अकारः अ अ इति अस्ति अनयोः पररूपम् एकादेशः अ इति तदाद्यत्वं पररूपं च तदनन्तरम् अदक किमिदं हा अदक त्यदादीनामः पररूपम् इति कृत्वा टिभागस्य अस्भागस्य इदानीम् अ इति रूपं तस्य तदनन्तरं जस्य शि शि इत्यस्य अकारेण सह इकारादेशः अदके इति रूपम् अकार अकारयोर्मध्ये पररूपं पुनः अदक इत्यत्र अकारस्य अ इति अकारस्य च पररूपं तदनन्तरं शि इति ईकारस्य अतो गुणे इति गुणादेशः अदके इति रूपं जायते एवम् अवगतं वा आं महोदय इदानीम् अधसोसेर्दादुदोमः इति सूत्रं सञ्चरति अत्र किं पश्यति अत्र असकारान्तस्य अधसः असकारान्तं वर्तते वा अत्र सकारः विद्यते वा अत्र नास्ति सकारस्तु नास्ति अतः अधसोसेर्दादुदोमः इति प्रवर्तते असकारान्तस्य अधसः किं भवति दकारस्य स्थाने मकारः तस्मात् परः दकारादुत्तरस्य वर्णस्य उकारादेशश्च भवति अदके इति रूपमासीत् इदानीम् अमुके इति भवति अमुके अत्र यदि अदसः इति एतदेव स्यात् अदसः इति एतदेव स्यात् तर्हि किं स्यात् अदसः उत्तरस्य अथवा अदस्सम्बन्धि योऽयम् ईकारः ऊकारः एकारश्च तत्र प्रगृह्यसंज्ञा भवति इति सूत्रः सूत्रार्थश्चेत् तत्र अत्रापि प्राप्नोति अमुके इत्यत्र अमुके इत्यत्रापि अधस्सम्बन्धि एकारः वर्तते परन्तु अयम् एकारः मकारात् परः नास्ति मकारात् परस्तु उकारः वर्तते एकारः मात्परः नास्ति यदि अत्र सूत्रे मात् इति पदं न स्यात् तर्हि अत्र अतिप्रसङ्गः स्यात् अमुके इत्यत्रापि इदं सूत्रं प्रविष्टं स्यात् तद्वारणार्थम् अतिप्रसङ्गवारणार्थं मात् इति पदम् उपन्यस्तम् अदसो मात् अदस्सम्बन्धे यो मकारः तस्मात् परः एव ईकार ऊकार एकारस्य प्रगृह्यसंज्ञा भवति अत्र अदस्सम्बन्धि मकारः वर्तते परन्तु तस्मात् परे एकारः नास्ति व्यवहितः अयम् एकारः उकारेण ककारेण च अतः अत्र प्रगृह्यसंज्ञा न भवति अमुके अत्र इत्यत्र प्रगृह्यस्वभावात् अमुके अत्र इति अमुके अत्र इति पर पूर्वरूपं भवति अवगतं वा सूत्र क्या करता है अदस शब्द का अव्यय और सर्वनाम अव्यय जितने भी हैं और जो सर्वनाम पद जितने भी हैं उनको अकच ये प्रत्यय विधान करता है और वो किसी अर्थ विशेष में नहीं करता है स्वार्थ में जैसे तद्धित प्रत्यय है वो परंतु वो किसी अर्थ विशेष को द्योतन करने में नहीं आता है जैसे अपत्यार्थ में अन्न प्रत्यय होता है
भावार्थ में शय प्रत्यय होता है, अर्थ विशेष में जो प्रत्यय होते हैं वैसे ये नहीं है, ये स्वार्थ को यानी जो अव्यय है, अव्यय का जो अर्थ है उसी अर्थ को बताने के लिए अकच प्रत्यय हो जाता है। ओके हाँ। परंतु उसका जो जगह है वो क्या है, वो टी भाग से पूर्व बैठता है। अव्यय के जो टी भाग है या सर्वनाम का जो टी भाग है उस भाग टी भाग से पूर्व बैठता है, इसकी उपस्थिति टी भाग से पूर्व होती है। ये वैसे तो सामान्य करके जितने भी प्रत्यय होते हैं वो प्रातिपदिक से परे बैठते हैं, है ना, प्रत्ययः परश्च इति नियमात्। परंतु अत्र प्रत्ययः परश्च इति नियमं बाधित्वा अत्र टिभागात् पूर्वं अयम् अकच् प्रत्ययः उपविशति। सकार सकार का लोप हो गया, नहीं सकार का तदादीनाम अह इस सूत्र से अकारादेश। ओके हाँ ठीक हाँ। अकारादेश होने के बाद जो टिभाग में जो अकार था उसका और सकार के स्थान में जो अकार हुआ है उन दोनों का पररूप एक आदेश हो गया, अ प्लस अ बन गया। तो उससे पहले अकच्छ आ गया। ओके हाँ उससे पहले अकच्छ वो स्वार्थ में हो जाता। अवगतं वा सर्वम्? अस्तु इदानीम् एतदेव सूत्रस्य एतावदेव सूत्रम् अदसोमात्। एतत् सूत्रम् अद्विवचनार्थम् आरब्धम्, अतः अत्र मुख्यमुदाहरणं तावत् बहुवचनरूपमेव। द्विवचनं तावत् पुरस्वादपि सूत्रात् सिद्ध्यति। इदं सूत्रम् आरब्धम् अद्विवचनार्थम्। अवगतं वा? अस्तु इदानीं द्वितीयं सूत्रं पश्यामः, शे इति। शे इति सूत्रं, शे इति एतत् प्रगृह्यसंज्ञं भवति। किमिदं शे इति? सुपामादेशः छन्दसि, न युष्मे वाजबन्धनः, अस्मे इन्द्रा बृहस्पति इति वेदेषु उक्तं, वेदेषु एवं दृश्यते। इदानीं इदं सूत्रं तावत् यत्र क्रमपाठः विकृतिपाठः क्रियते वेदानां तत्र उपयुक्तं भवति। वस्तुतः शे इति सूत्रं नाम शे इति कुत्र उपलभ्यते इति चेत् सुपां स्थाने छन्दसि एते आदेशाः भवन्ति। सुपां सुलुक् पूर्वसवर्णा छेया डाड्या या जालः इति सूत्रं स्मृतं स्यात्। श्रुतं वा? सुपां सुलुक् पूर्वसवर्णा छेया डाड्या या जालः अमोमश लोपस्थ आत्मनेपदेशु ध्वमोध्वात् इति सप्तमाध्यायस्य प्रथमे पादे वर्तते इदं सूत्रम्। एकवारं अवलोकयन्तु अष्टाध्यायी मध्ये 7.1 प्रायेण विंशतितमात् ऊर्ध्वं, विंशतेः ऊर्ध्वं अथवा त्रिंशते त्रिंशतः ऊर्ध्वं वा स्यात्। सुपां सुलुक् पूर्वसवर्णा छेया डाड्या या जालः इति सूत्रम्। प्राप्तं वा? एकोनचत्वारिंशत्तमं सूत्रम्। ओ एकोनचत्वारिंशत्। तत्र सुपां छन्दसि इति वर्तते, तत्र वर्तते वा? तत्र पश्यन्तु कृपया छन्दसि इति वा सूत्रे त्वापिच्छन्दसि सुपां सुलुक् पूर्वसवर्णा छेया डाड्यया जालः इति सूत्रम्। सुपां स्थाने सु इति आदेशः भवति। सुपां सु लुक् पूर्वसवर्ण शे याट् याच् आलः एवम् एते आदेशाः भवन्ति। तत्र सुपां स्थाने यः शे इति आदेशः भवति तस्य अत्र ग्रहणं भवति। तस्मात् सूत्रात् यत् शे इति आदेशः भवति, योऽयं शे इति आदेशः क्रियते सुपां स्थाने, तस्य शे इति शब्दस्य अत्र ग्रहणं क्रियते। सुपां स्थाने यः शे तस्य अत्र ग्रहणं, शे इति एतत् प्रगृह्यसंज्ञं भवति। किमिदं शे इति? सुपाम् आदेशः छन्दसि, अयं शे इति शब्दः सुपाम् आदेशः भवति, आदेशरूपः भवति। कुत्र भवति?
सर्वत्र लोके तावत् न दृश्यते खलु इति चेत् छन्दसि भवति। किम् उदाहरणं तस्य इति चेत् न युष्मे वाजबन्धनः अस्मे इन्द्रा बृहस्पति इति उदाहरणं प्रदर्शितं। तत्र युष्माकम् इत्यस्मिन् अर्थे युष्मे इति रूपम्, अस्माकम् इत्यस्मिन् अर्थे अस्मे इति रूपम्। षष्ठी विभक्तेः बहुवचने बहुवचनस्य आम् इत्यस्य शे इति आदेशो भवति। अस्माकम् इत्यस्य स्थाने अस्मे इति रूपम्, युष्माकम् इत्यस्य स्थाने युष्मे इति रूपं भवति। न युष्मे वाजबन्धनः अस्मे इन्द्रा बृहस्पति इत्यादिषु युष्मे अस्मे इत्यत्र शे प्रत्ययान्तस्य युष्मे शब्दस्य अस्मे शब्दस्य च उदाहरणं प्रदर्शितम्। एतत् अत्र युष्मे वाजबन्ध न युष्मे वाजबन्धनः इत्यत्र प्रगृह्यसंज्ञा कुत्र, प्रगृह्यसंज्ञायाः किं प्रयोजनम् इति चेत् प्रकृतिभावः खलु। यत्र यत्र प्रगृह्यसंज्ञा भवति तत्र तत्र प्रकृतिभावः भवति, तत्र सन्धिकार्यं न भवति। अत्र न युष्मे वाजबन्धनः इत्यत्र प्रकृतिभावस्य किं स्थानमेव नास्ति खलु इति शङ्का भवति। तस्य समाधानं विधीयते, एतत्तु वेदे एवं वाक्यमस्ति न युष्मे वाजबन्धनः अस्मे इन्द्रा बृहस्पति इति, अन्यत्र अन्यत्र उक्तम् एतद् वाक्यद्वयं। तस्य यदा क्रमपाठे पदपाठे एवं विकृतिपाठे यदा अनुकरणं क्रियते तदा युष्मे इति इति भवति। यदि भवन्तः क्रमपाठं वा पदपाठं वा यदि श्रुतवन्तः स्यात् तर्हि श्रुतवन्तः तर्हि तत्र इति शब्दस्य अनुकरणं बहुधा भवति। यदि अहम् एकं वाक्यं वदामि अथवा भवन्तः एकं श्लोकम् उच्चारयन्तु यत्किमपि वा श्लोकम् उच्चैः उच्चारणीयं वा महोदय किमपि यत्किमपि वा उच्चैः उच्चारयन्तु चिन्ता नास्ति। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने संस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वमुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम् इति। एवम् इदं श्लोकम् अयं श्लोकः, अस्य श्लोके अस्मिन् श्लोके कति पदानि कति सन्ति इति चेत् वयं कथं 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 परिगणयामः। तत्र वैदेही इति एकं पदं, सहितम् इति द्वितीयम्, एवम् एकैकस्य पदस्य अनन्तरम् इति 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 पदं संयोज्य अत्र परिगणनां कुर्मः, एवं खलु। एवमेव वेदे अपि एवमेव क्रमः, अयमेव क्रमः। पदपाठे क्रमपाठे च यदा अग्निमीळे पुरोहितं यज्ञस्य देवमृत्युजं होतारं रत्नधातमिति एवं यथा ते मन्त्रान् उच्चारयन्ति तस्य क्रमपाठे वा पदपाठे वा किं कुर्वन्ति ते वैदिकाः इति चेत् एकैकं पदम् इति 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 पदं संयोज्य तत्र पदं विभाजयन्ति, पदविभागं कृत्वा इति इति पदं संयोजयन्ति ते। एतद् अनुकरणरूपं वर्तते, एवं वा। अग्निम् इति अग्निम्, ईळे इति ईळे, पुरोहितम् इति पुरोहितम्, एवं कृत्वा ते पदविभागं कुर्वन्ति। पदविभागवेलायां ते इति इति पदं योजयन्ति। तदा अस्य सूत्रस्य उपयोगः भवति। युष्मे इति एकं पदम् इति यदा ते भवन्ति इति उच्चारयन्ति तदा युष्मे इति शब्दस्य अनन्तरम् इति इति पद संयोगे किं भवति, युष्मे इति शब्दस्य अनुकरणम् इदं युष्मे। न युष्मे वाजबन्धनः इति वाक्ये वेदवाक्ये विद्यमानस्य युष्मे इति पदस्य अनुकरणरूपं पदं युष्मे, तस्य अनन्तरम् इति इति पदं संयोज्य ते पदविभागं कुर्वन्ति। हरि ओम्।
इदानीं तत्र युष्मे इत्यत्रयोयम् एकारः विद्यते अयम् एकारः कस्य एकारः अयम् इति चेत् शे इत्यस्य तस्य शे इत्यस्य प्रगृह्यसंज्ञा अस्ति अतः इति शब्दे परे अस्य सन्धिकार्यं न भवति एकारस्य इकारस्य च मध्ये परस्परं सन्धिकार्यं न भवति युष्म इति न भवति यदि अत्र शे इत्यस्य प्रगृह्यसंज्ञा न स्यात् तर्हि पदकाराः किं कुर्वन्ति पदकाराः युष्म इति विभागं कुर्वन्ति इदानीं शे इति सूत्रमस्ति अतः ते कथं विभागं कुर्वन्ति इदानीम् इति चेत् युष्मे इति इत्येव न तु युष्म इति एवं वा अवगतं वा अवगतं महोदय इदं सूत्रं तावत् लौकिक लौकिके अस्य सूत्रं लौकिकोदाहरणप्रदर्शनार्थम् इदं सूत्रं नास्ति इदं सूत्रं केवलं छान्दसं शे इति सूत्रम् इदं सूत्रं तावत् छन्दसि तत्रापि ये पदकाराः सन्ति पदपाठं ये वर्तयन्ति क्रमपाठं ये वर्तयन्ति तेषां कृते इदं सूत्रम् न युष्मे वाजबन्धनः अस्मे इन्द्रा बृहस्पति इत्यस्य यदा ते पदपाठं वा क्रमपाठं वा कुर्वन्ति तत्र युष्मे शब्दस्य अनन्तरं यदा इति शब्दस्य प्रयोगं कुर्वन्ति तदा तत्र प्रकृतिभावं कृत्वा उच्चारयन्ति युष्मे इति अस्मे इति त्वे राजः मे राजः इत्यपि क्वचित् वेदे दृश्यते त्वे राजः तव इति षष्ट्यर्थे शे नस् इत्यस्य स्थाने शे आदेशः तव ऐश्वर्यम् इत्यस्मिन् अर्थे अथवा मम ऐश्वर्यम् इत्यस्मिन् अर्थे मे राजः त्वे राजः इति तत्र त्वे इति मे इति यदा एते उच्चारयन्ति तत्र मे शब्दस्य त्वे शब्दस्य प्रकृतिभावं कृत्वा सन्धिकार्यम् अकृत्वा उच्चारयन्ति एवम् अवगतं वा अवगतं महोदय मम एकः प्रश्नः अस्ति लौकिकभाषायै यानि सूत्राणि प्रणीतानि मुनिना तानि सर्वाणि सूत्राणि छन्दसि अपि प्रवर्तन्ते वा सन्धिसूत्राणि क्वचित् प्रवर्तन्ते अवश्यं प्रवर्तन्ते क्वचित् वेदेषु एव भवति अतः तत्र छन्दसि इति उक्तं भवति यत् लौकिकवेदसाधारणं भवति वैदिकलौकिकसाधारणं भवति तत्र किमपि नोक्तं भवति यत् केवलं भाषायामेव भवति लौकिके एव प्रयोगः भवति तस्य तत्र क्वचित् भाषायां सदवसश्रुवः इति सूत्रमेकं वर्तते तत् केवलं भाषाविषये लौकिके प्रयोगे एव भवति छन्दसि तथा न भवति भाषायां सदवसश्रुवः इति सूत्रमेकं वर्तते तत्तु वार्तिकम् अथवा किमपि तत्तु वार्तिकं तत् भाषायां सदवसश्रुवः इति सूत्रमेव विद्यते लौकिके प्रयोगे इदं सूत्रं न तु छन्दसि इति तस्य तात्पर्यं क्वचित् छन्दसि इत्येव भवति तत्र केवलं छन्दोविषयकं तत्सूत्रं यत्र एतदुभयं नास्ति तत् उभयसाधारणं लौकिके अपि भवति प्रयोगे छन्दसि प्रयोगे अपि तस्य प्रयोगः भवति छान्दसम् एतदेव एकम् उदाहरणम् अस्मे इन्द्रा बृहस्पति इति इदानीं यदि पदकाराणां नास्ति केवलं छन्दसि मूले वेदे एव इदं सूत्रं प्रवर्तते इति चेत् तर्हि कुत्रापि अस्य उदाहरणं न सिद्ध्यति कुतः इति चेत् यत्र यत्र शे शब्दस्य उपयोगः भवति तत्र तत् सर्वत्रापि अथवा बहुत्र किं नास्ति प्रगृह्यसंज्ञाप्रयोजकं विषयं किमपि नास्ति प्रगृह्यसंज्ञा अत्र प्रवृत्ता स्यात् तेन प्रकृतिभावः सिद्ध्यति इति
तत्र प्रकृतिभावस्य कोऽपि विशेषः नास्ति कुत्र न युष्मे वाजबन्धनः इत्यत्र प्रकृतिभावस्य किमपि प्रसक्तिरेव नास्ति कुतः इति चेत् प्लुतप्रगृह्य अचिनित्यम् इति उच्यते अजादिपदं किमपि नास्ति अत्र तु हलादिपदं वर्तते अतः अत्र प्रगृहसंज्ञायाः किमपि प्रयोजनम् अत्र न युष्मे वाजबन्धनः त्वे राजः मे राजः इत्यादिषु नास्ति एतदेव एकम् उदाहरणं भवति किम् अस्मे इन्द्रा बृहस्पति इति अस्मे इन्द्रा बृहस्पति इत्यत्र अस्मे इन्द्रा इत्यत्र एकारादनन्तरः इति अजादिशब्दः वर्तते तत्रैव प्रगृहसंज्ञा प्रवृत्ता स्यात् एकमुदाहरणार्थम् एकस्य उदाहरणस्य कृते एकं सूत्रं प्रणनीयं रचनीयं वा इति शङ्का आयाति तदपि छन्दसि तु सर्वं भवति खलु क्वचित् प्रकृतिभावः क्वचित् अप्रकृतिभावः एतत् सर्वं सिद्ध्यति खलु छन्दसि तु सर्वे विधजः भवन्ति खलु छन्दसि इति चेत् तत्र उच्यते छान्दसम् एतदेव एकम् उदाहरणम् अस्मे इन्द्रा बृहस्पति इति तत्र तथा पाठात् इतरत्तु इतरत्तु इत्यत्र युष्मे इति अस्मे इति त्वे इति मे इति यदा ये एते विकृतिपाठकाः सन्ति ते यदा इति शब्दं प्रयुज्य त्वे शब्दं मे शब्दम् इति पाठं कुर्वन्ति तेषां कृते इतरत्तु लौकिकम् अनुकरणं युष्मे इति अस्मे इति त्वे इति मे इति लौकिकम् इत्युक्ते पदपाठे अथवा क्रमपाठे इत्यर्थः लौकिके इत्युक्ते सामान्यभाषायाम् इति न तेषां यदा विकृतिपाठे इत्यर्थः विकृतिपाठः तावत् लौकिकः अपौरुषेयं नास्ति अपौरुषेयं तु केवलं वेदाः विकृतिपाठाः ये सन्ति ते सर्वे अपि पौरुषेयाः एव अपौरुषेयस्तावत् वेदाः एव केवलम् एवं च तेषां मनुष्यैः तत्र प्रणयनं कृतं विकृतपाठानां प्रणयनं मनुष्यैः कृतम् इति कृत्वा तेषां लौकिकत्वम् इतरत्तु लौकिकम् अनुकरणम् इति उक्तम् अवगतं वा आं महोदय इदानीम् एकः प्रश्नः आयाति इदं तत्र नास्ति कुत्र वृत्तिमध्ये नास्ति परन्तु व्याख्याने पदमञ्जरी न्यासे च इदम् एकम् उपलक्षितं वर्तते अयं शे इति सूत्रम् इति उच्यते तत् काशः इति एकं पदं वर्तते इति एकः शब्दः काशः तृणविशेषः तस्य सप्तमी विभक्तौ किं भवति काशे इति रूपं भवति काशः रामः इति शब्दस्य रामे इति यथा भवति एवं काशशब्दस्यापि सप्तमीविभक्तौ काशे इति भवति तस्य शे इत्यस्य किमर्थम् अत्र परिगणनं नास्ति इति पृच्छकः एकः पृच्छति किमिति काशशब्दस्य सप्तमीविभक्तौ काशे इति यद्रूपं भवति तस्य काशे इति शब्दस्य एकदेशस्य शे इत्यस्य अस्मिन् सूत्रे किमर्थं परिग्रहः नास्ति इति किं स्यात् एवं सति किं स्यात् काशे अत्र इत्यत्रापि प्रकृतिभावः स्यात् इष्यते वा इति चेत् नेष्यते परं कथं वारणीयं तत् काशे शब्दे काशे अत्र इत्यत्र शे इति सूत्रं कथं वारणीयं तत् प्रवर्तते खलु शे रूपं दृश्यते खलु इति चेत् अत्र लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति इयम् एका परिभाषा वर्तते लाक्षणिकं प्रतिपदोक्तम् इति लक्षणात् निष्पन्नं नाम सूत्रात् निष्पन्नं यद्भवति तत् लाक्षणिकं प्रतिपदोक्तं साक्षात् उच्चारितम् इत्यर्थः प्रतिपदोक्तम् इत्यस्य साक्षात् उच्चारितम् इत्यर्थः अयं शे इति पदं साक्षात् कुत्र उच्चारितम् सुपां सुलुक् पूरसवर्ण शे इति तत्र साक्षात् शे इति पदम् उच्चारितम् अत्र यत् काशे इत्यत्र योऽयं शे इति रूपं दृश्यते काशशब्दस्य तत् किं साक्षात् उच्चारितं वा इति चेत् न एतत्तु लक्षणात् सम्पन्नं काश
शब्दं वर्तते तत्र ई काशशब्दाद् उत्तरस्य सप्तमी भक्तेः एकवचनं नी तस्य इकारे अकार इकारयोर् मध्ये एकादेशः ए इति एतद् लाक्षणिकं शे इति रूपं न तु साक्षात् उच्चारितम् एवं वा अतः यदा प्रसङ्गे यस्मिन् प्रसङ्गे लक्षणस्य लाक्षणिकस्य प्रतिपदोक्तस्य च उभयोः ग्रहणं यत्र भवति तत्र कस्य ग्रहणं कर्तव्यं कस्य ग्रहणं न्याय्यम् इति चेत् प्रतिपदोक्तस्य ग्रहणं न्याय्यम् अवगतं वा अवगतम् लोके अपि तथा द्रष्टुं शक्यते एकस्य रामदासः इति नाम अस्ति वर्तते दासः रामदासः इति नाम वर्तते सर्वे तं दास इति आह्वयन्ति एकः साक्षात् दासः वर्तते तस्य नाम किमपि अस्ति अन्यत् परन्तु सः दासभूतः इदानीं दासम् आह्वयतु इति चेत् कम् आह्वयन्ति रामदासम् आह्वयन्ति कुतः सः साक्षात् उच्चारितः तस्य नाम एवं वा अन्यः एकः दासभूतः वर्तते सर्वेण्ट् वर्तते कश्चित् दासभूतः तस्य नाम किमपि अन्यदस्ति रमेशः इति वा गिरीशः इति वा किमपि एवं दासम् आह्वयन्तु इति चेत् कम् आह्वयन्ति रामदासमेव आह्वयन्ति कुतः तस्य नाम दास इति अस्ति अयं साक्षात् प्रतिपदोक्तः अन्यः रमेशः यः दासभूतः वर्तते सः तावत् लाक्षणिकः तस्य वृत्तिः अथवा तस्य स्वभावः अथवा तस्य परिचर्या लक्षणं सर्वं दृष्ट्वा तत् लाक्षणिकं दासत्वं कुत्र रमेशे प्रतिपदोक्तं दासत्वं रामदासे एवमेव अत्रापि लाक्षणिकं कुत्र वर्तते काशे इत्यत्र शे प्रतिपदोक्तं कुत्र वर्तते सुपां सुलुक् पूर्वसवर्णाध्येया डाड्यया जालः इत्यत्र तत्र प्रतिपदोक्तं शे इत्येव साक्षादुच्चारितम् अतः अनयोर्मध्ये कस्य ग्रहणं न्याय्यं भवति इति चेत् प्रतिपदोक्तस्य ग्रहणं न्याय्यं भवति साक्षादुच्चारितस्य ग्रहणं न्याय्यं भवति तेन सुपामादेशस्य शे इत्यस्यैव ग्रहणं भवति न तु काशे इति शब्दे लाक्षणिकस्य शे इत्यस्य अवगतं वा सुपां सुलुक् पूर्वसवर्णाध्येये इति प्रतिपदोक्तस्य शे शब्दस्य ग्रहण सम्भवे लाक्षणिकस्य काशे शब्दैकदेशस्य शे इत्यस्य ग्रहणं न भवति किमर्थं न भवति इयं परिभाषा वर्तते अतः लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्य ग्रहणं भवति प्रतिपदोक्तस्यैव ग्रहणं भवति तत्र एव शब्दस्य त्यागः जातः अस्मिन् टङ्कने दोषः प्रतिपदोक्तस्यैव ग्रहणं परिभाषा पुनः एकवारं शनैः शनैः वदतु महोदय अस्तु लक्षणप्रतिपदोक्तयोः अस्तु अस्तु लिखतु लिखतु लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् प्रतिपदोक्तस्य एव ग्रहणं प्रतिपदोक्तस्यैव ग्रहणं भवति लब्धं वा तत्र एव शब्दस्य अत्र त्यागः जातः लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्य ग्रहणमित्येव टङ्कितं मया क्षम्यतां तत्र एव शब्दस्यापि संयोगः स्यात् लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषा एवं परिभाषाबलात् तत्र काशे इत्यत्र अस्य सूत्रस्य प्रवृत्तिर्न भवति केवलं यत्र यत्र शे इति आदेशः भवति सुपां सुलुक् इति तत्रैव इदं सूत्रं प्रवर्तते महोदय सुपां सुलुक् सूत्रम् अङ्गाधिकारे नास्ति वा अङ्गाधिकारे वर्तते सप्तमाध्यायस्य प्रथमपादे तस्य च तदन्तस्य च इति परिभाषा अस्ति भवतु तेन एतत्
इयं परिभाषा न प्रवर्तते किम् अंगाधिकारे तस्य च तदन्तस्य च इति अम्भवति तेन शे इति कृते काशे इत्यपि भवति किल न शे इत्युक्ते कस्य ग्रहणं कर्तव्यम् इदानीम् इति चेत् शे इति शब्दस्य ग्रहणं न भवति नाम काशे इत्यत्र योयं शे शब्दः तस्य ग्रहणं नैव सम्भवत्येव कुतः अयं शे शब्दः तावत् काशे इत्यत्र योयं शे सतु लाक्षणिकः न तु प्रतिपदोक्तः साक्षात् उच्चारितः शे कुत्र युष्मे इत्यादिषु युष्मे इत्यत्र साक्षात् शे शब्दः दृश्यते तत्र सुपां स्थाने शे इति आदेशः साक्षात् भवति एकः तावत् शे इति साक्षात् उच्चारितो वर्तते अपरशब्दः शे इति तावत् लाक्षणिकः लक्षणात् सम्पद्यते इत्युक्ते शकारः काश इति शकारस्य उत्तरः अकारः तदनन्तरं सप्तमीविभक्तेः इकारः अनयोर्मध्ये परस्परम् एकादेशः एकारः काशे इति इदानीं किमिदं लाक्षणिकं रूपम् अपरा एका अपरा परिभाषा च वर्तते अर्थवद्ग्रहणे नानर्थकस्य इति तां परिभाषामपि अत्र संयोक्तुं पारयामः को अर्थः तस्य अयम् अर्थवद्ग्रहणे अनर्थकस्य ग्रहणं न भवति इति सार्थकस्य निरर्थकस्य च उभयोः ग्रहणं यदा सम्भवति तदा सार्थकस्यैव ग्रहणं कर्तव्यं निरर्थकस्य ग्रहणं न कर्तव्यम् इति इदानीं सुपां स्थाने योऽयं शे इति आदेशः क्रियते तस्य अर्थवत्ता भवति वा अस्ति वा नास्ति वा सुपां स्थाने युष्माकम् इति आकम् इत्यस्य स्थाने योऽयं शे इति आदेशः भवति विभक्तेः स्थाने शे इति आदेशः भवति इदानीं शे इति अयम् आदिष्टभूतः एकारः अयं सार्थको वा निरर्थको वा सार्थकः खलु सार्थकः एवमेव काशे इत्यत्र काशशब्दस्य इकारस्य च मध्ये परस्परम् एकादेशः काशे इदानीं काशे शब्दावयवस्य शकार एकारयोर्मध्ये अर्थवत्ता अस्ति वा नास्ति महोदय नास्ति अतः अर्थवद्ग्रहणेन अनर्थकस्य इति अर्थवद्ग्रहणपरिभाषामपि संयोज्य अत्र वारणं कर्तुं शक्यते अर्थवद्ग्रहणे नानर्थकस्य इति परन्तु तस्मादपि प्रबलं कारणम् इदमेव किं लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणं किमर्थम् इति चेत् अर्थवत्वम् अनर्थवत्वं तु अन्यदा भवति यदि प्रतिपदोक्तम् अथवा लाक्षणिकं यदि अस्ति तत् स्वरूपतः क्षम्यताम् अर्थवद्ग्रहणे नानर्थकस्य इति पदम् अथवा इयं परिभाषा तदा प्रवर्तते यत्र रूपतः साम्यं स्यात् रूपं समानं स्यात् शे इति रूपं काशे इत्यत्रापि लभेत एवं युष्मे इत्यत्रापि शे इति पदं साक्षात् शे इति रूपं शे इति शकार एकाररूपमेव युष्मे इत्यत्रापि यदि उपलभ्यते तर्हि उभयत्र उपलब्धिं दृष्ट्वा तत्र अर्थवद्ग्रहणे अनर्थकस्य ग्रहणं नास्ति इति मां परिभाषां सञ्चारयितुं शक्यते परन्तु अत्र किं भवति अस्मे इत्यत्र अथवा युष्मे अस्मे द्वे मे इत्यादिषु शे इति रूपं नास्ति तस्य केवलम् ए रूपं वर्तते ए इति रूपं वर्तते अस्ति वा एवं काशे इत्यत्र तावत् शकार एकार उभौ अपि तत्र दृश्येते शे इति रूपेण अतः शङ्का जाता पृच्छकस्य शे इति अत्र तु साक्षात् लभ्यते युष्मे अस्मे इत्यत्र तु एकारः एव दृश्यते किमर्थं शे इत्यत्र काशे इत्यत्र शे योजं विद्यते तस्य ग्रहणं किमर्थं न क्रियते किमर्थम् एकारस्य युष्मे इत्यत्र केवलस्य एकारस्य ग्रहणं क्रियते इति चेत् अत्र उक्तं प्रतिपदोक्तम् अत्र शे इति रूपं कुत्र सूत्रे सुपां सुलुक् पूर्वसवर्णाच्छेया डाड्यया जालः इति सूत्रे तावत् शे इति साक्षादुच्चारितं वर्तते
अतः तस्यैव ग्रहणम् इदानीं नास्ति शकारः न श्रूयते परन्तु यदा आदिष्टः तदा तु शेरूपेण आदिष्टः अतः सावत् प्रतिपदोक्तः अत्र योऽयं काशे इत्यत्र शे स तु लाक्षणिकः प्रतिपदोक्तः नास्ति अतः अस्य ग्रहणं न भवति समाहितं वा अवगतं वा भवतु लक्षणप्रतिपदोक्तपरिभाषाम् उपयुज्य अत्र सर्वं सम्पन्नम् एवं च का अधसोमात् इति एतत् सूत्रम् अद्विवचनार्थं शे इति सूत्रं वैदिकप्रयोगे वैदिके प्रयोगे न तु भाषायाम् एवं विभागः स्मरणीयः भवतु अत्र समापयामः वा अद्य किञ्चित् पूर्वमेव समापयामः निपात एका जनाङ्ग इति सूत्रम् अग्रिमकक्षायां पठामः अत्र अद्य एतावत् भवतु अस्तु धन्यवादः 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 प्रष्टव्यं किमपि अस्ति वा प्रष्टव्यं यत् किमपि अस्ति चेत् कृपया